गुरुर् ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरा गुरुर्साक्षात् परम तस्मै श्री गुरुवे नमः तस्मै श्री गुरुवे नमः तस्मै श्री गुरुवे नमः अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरुवे नमः तस्मै श्री गुरुवे नमः तस्मै श्री गुरुवे नमः शरीरं स्वरूपं तथा वाकलत्रं शरीरं स्वरूपं तथा वाकलत्रं यशश्चारुचित्रं गणं मेरुतुल्यं शरीरं स्वरूपं तथा वाकलत्रं यशश्चारुचित्रं गणं मेरुतुल्यं मनश्चेन लग्नं गुरु रन्ध्रिपद्मे मनश्चेन लग्नं गुरुरन्ध्रिपद्मे ततः किं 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 शरीरं स्वरूपम् वाकलत्रं यशश्चारुचित्रं गणं मेरुतुल्यं मनश्चेन लग्नं गुरुरन्ध्रिपद्मे मनश्चेन लग्नं गुरुरन्ध्रिपद्मे ततः किं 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 कलत्रं धनं पुत्रपौत्रादि सर्वं कलत्रं धनं पुत्रपौत्रादि सर्वं ग्रहं बान्धवा सर्वमेतद्धि जातम् कलत्रं धनं पुत्रपौत्रादि सर्वं ग्रहं बान्धवा सर्वमेतद्धि जातम् षडङ्गादिभेदौ मुखे शास्त्रविद्या षडङ्गादिभेदौ मुखे शास्त्रविद्या कवित्वादिगद्यं सुपद्यं करोति षडङ्गादिभेदौ मुखे शास्त्रविद्या कवित्वादिगद्यं सुपद्यं करोति
मनस्ते न लग्नं गुरुरन्ध्रिपद मे मनस्ते न लग्नं गुरुरन्ध्रिपद मे ततः किं शेषु मान्यः स्वदेशेषु धान्यः विदेशेषु मान्यः स्वदेशेषु धान्यः सदाचारवृत्तेषु मात्यो न चान्यः विदेशेषु मान्यः स्वदेशेषु धान्यः सदाचारवृत्तेषु मात्यो न चान्यः क्षमामण्डले भूपभूपालवृन्दे क्षमामण्डले भूपभूपालवृन्दे सदा सेवितं यस्य पादारविन्दम् क्षमामण्डले भूपभूपालवृन्दे क्षमामण्डले भूपभूपालवृन्दे सदा सेवितं यस्य पादारविन्दम् मनश्चेन लग्नं गुरुरन्ध्रिपद्मे मनश्चेन लग्नं गुरुरन्ध्रिपद मे ततः किं यशो मे गतं दीक्षुदानप्रताप यशो मे गतं दीक्षुदानप्रताप जगद्वस्तु सर्वं करेयतु प्रसादात् यशो मे गतं दीक्षुदानप्रताप जगद्वस्तु सर्वं करेयतु प्रसादात् न भोगेन योगेन वा भाजिराजौ न भोगेन योगेन वा भाजिराजौ न कान्ता सुखेनैव वित्ते सुचित्तम् न भोगेन योगेन वा भाजिराजौ न भोगेन योगेन वा भाजिराजौ न कान्ता सुखेनैव वित्ते सुचित्तम् मनस्तेन लग्नं गुरुरन्ध्रिपद्मे मनश्चेन लग्नं गुरुरन्ध्रिपद्मे ततः किं अरण्येन वासस्य गेहेन कार्ये अरण्येन वासस्य गेहेन कार्ये न देहो मनो वर्तते मे त्वमन्ये अरण्येन वासस्य गेहेन कार्ये न देहो मनो वर्तते मे त्वमन्ये अनर्घ्राणि रत्नानि भुक्तानि
ज्ञानानि सम्यक् अनर्घ्याणि रत्नानि भुक्तानि सम्यक् समालिङ्गिता कामिनी यामिनीषु अनर्घ्याणि रत्नानि भुक्तानि सम्यक् अनर्घ्याणि रत्नानि भुक्तानि सम्यक् समालिङ्गिता कामिनी यामिनीषु मनश्चेन लग्नं गुरुरन्ध्रिपद्मे मनश्चेन लग्नं गुरुरन्ध्रिपद्मे ततः किं ततः किं ततः किं ततः किम् ततः किं ततः किं ततः किं ततः किम् गुरोराष्टकं यः पठेत् पुण्यदेहि गुरोराष्टकं यः पठेत् पुण्यदेहि यति भूपति ब्रह्मचारी च गेहि गुरोराष्टकं यः पठेत् पुण्यदेहि गुरोराष्टकं यः पठेत् पुण्यदेहि यति भूपति ब्रह्मचारी च गेहि लभे द्वाञ्जतार्थं पदं ब्रह्म संसं लभे द्वाञ्जतार्थं पदं ब्रह्म संसं गुरुरक्तवाक्ये मनो यस्य लग्नम् लभे द्वाञ्जतार्थं पदं ब्रह्म संसं गुरुरक्तवाक्ये मनो यस्य लग्नम् मनश्चेन लग्नं गुरुरन्ध्रिपद्मे मनश्चेन लग्नं गुरुरन्ध्रिपद्मे ततः किं ततः किं ततः किं ततः किम् ततः किं ततः किं ततः किं ततः किम् शरीरं स्वरूपं तथा वाकलात्रं शरीरं स्वरूपं तथा वाकलात्रं यशसि चारुचित्रं घनं मेरुतुल्यम् शरीरं स्वरूपं तथा वाकलात्रं यशसि चारुचित्रं घनं मेरुतुल्यम् मनश्चेन लग्नं गुरुरन्ध्रिपद्मे मनश्चेन लग्नं गुरुरन्ध्रिपद्मे ततः किं ततः किं ततः किं ततः किम् ततः किं ततः किं ततः किं ततः किम् ततः किं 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 ततः किं